जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाग्नं प्रणतोऽस्मि दिवाकरम्। ॐ अस्य श्री आदित्यकवच महामन्त्रस्य यज्ञवालको महर्षिः अनुष्टोप जगतिश्छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। दयाचलमागत्यं वेदरूपमनामयं तुष्टा वा पर्याभक्त्या वालखित्यादिभिर्वितं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन्नाम यश सूर्यकवचं सदा घृणी पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानु अर्कं पातु मुखं तथा जिह्वां पातु जगन्नाथं कण्ठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्चो नाभि पातु नभोमणिः द्वादशात्मः कटिः पातु सविता पातु सिकिङ्किणी उरु पातु सुरेश्रेष्ठ जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलं पातु त्वसामपतिः पादो वभ्रस्तदः पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायणः जगत्पते अयातयामं तं कञ्चित् देवरूपं प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेमयो देवो रथारूढः समागतः।